उषःकालगम्य मुदात्तस्वरूपां अकार प्रविष्टा मुदाराङ्गभूषां अजेशादिवन्द्या मजार्चाङ्गभाजां मनोपम्यरूपां भजाम्यादिसन्ध्यां सदाहं सयानां स्फुरद्रत्नवस्त्रां वराभीतिहस्तां खगाम्नायरूपां स्फुरत्स्वाधिकामक्षमालां च कुम्भं दधानामहं भावये पूर्वसन्ध्यां प्रवाळप्रकृष्टाङ्गभूषोज्ज्वलन्तीं सकेट्टोल्लसद्रत्नराजा प्रभातां विशालोरुभासाङ्कुचाश्लेषहारां भजे बालिकां ब्रह्मविद्यां विनोदां स्फुरच्चन्द्रकान्तां शरश्चन्द्रवक्त्रां महाचन्द्रकान्ताद्रिपीनास्तनाढ्यां त्रिशूलाक्षहस्तं त्रिनेत्रस्य पत्नीं वृषारूढपादं भजे मध्यसन्ध्यां षडाधाररूपां षडाधारगम्यां षडध्वातिशुद्धां यजुर्वेदरूपां हिमाद्रे सुतां कुन्ददं तावभासां महेशार्धदेहां भजे मध्यसन्ध्यां सुषुम्नान्तरस्थां सुधासेव्यमाना मुकारान्तरस्थां द्वितीयस्वरूपां सहस्रार्करश्मि प्रभासत्रिनेत्रां सदा यौवनाढ्यां भजे मध्यसन्ध्यां सदा सामगानां प्रियां श्यामलाङ्गीं अकारन्तरस्थां करोल्लासिचक्रां गदापद्महस्तां ध्वनत्पाञ्चजन्यां खगेशोपविष्टां भजे मास्तसन्ध्यां प्रगल्भस्वरूपां स्फरत्कङ्कणाढ्यां अहं लम्बमानस्तनप्रान्तहारां महानीलरत्नप्रभाकुण्डलाभ्यां स्फुरत्स्मेरवक्त्रां भजे तुरीयसन्ध्यां सदा तत्त्वमस्यादिवाक्यैकगम्यां महामोक्षमार्गे कपाथेयरूपां महासिद्धविद्याधरैः सेव्यमानां भजेऽहं भवोत्तारिणीं तुर्यसन्ध्यां हृदं भोजमध्ये परां नायनीडे सुखासीनसद्राजहंसं मनोज्ञां सदा हेमभासां त्रयी विद्यमध्यां भजामस्तु वावो पदामस्मरामः सदा तत्पदैस्तूयमानां सवित्रीं वरेण्यां महाभाररूपां त्रिनेत्रां सदा देवदेवादिदेवस्य पत्नीं महंधी महित्यादिपादैकजुष्टां अनाथं दरिद्रं दुराचारयुक्तं शठं स्थूलबुद्धिं तथा धर्महीनं त्रिसंध्यं जपध्यानहीनं महेशीं परं चिन्तयामि प्रसीदत्वमेव इतीदं भुजंगं पटेद्यस्तु भक्त्या समाधाय चित्ते सदा श्रीभवानीं त्रिसंध्यस्वरूपां त्रिलोकैकवंद्यां
समुक्तो भवेत् सर्व पापैरजस्रम्। स्वस्ति श्री गायत्री भुजंगस्तोत्रम् संपूर्णम्।